विश्वस्याभिनवोन्मेषान् दिव्यवाचा विवृण्वति सेयं साप्ताहिकी सद्भिः सेव्यतां संवितन्वति। अयि सहृदयाः श्रोतारः आकाशवाण्याः सुविशिष्टस्य संस्कृत साप्ताहिकीति कार्यक्रमस्य अभिनवे अंकेऽस्मिन् भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनं च। सहृदयानां मनोविनोदकरं नूतनम् अंकम् आदाय समुपस्थितोऽस्मि अहं दिव्यानन्द झा। प्रिया श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अयि सज्जनाः श्रोतारः, वयं जानीमः यत् सुखस्य प्राप्तिः सत्कर्मणा, दुःखस्य च असत्कर्मणा भवति। अतः सततं सत्कर्माणि करणीयानि अस्माभिः इति वदन्ति नीतिनिपुणाः। सम्प्रति एतादृक् भावभरितं सुभाषितमेकम् आदाय उपस्थितास्ति मम सहयोगिनी लता। तर्हि श्रूयतां भवद्भिः। सदैव सत्कर्म कुर्वीत, न सत्कर्म कदाचन। सुखं सत्कर्मणा लभ्यम्, असता दुःखमेव च। सदा सत्कर्म करना चाहिए, असत्कर्म नहीं करना चाहिए, क्योंकि सत्कर्म से सुख मिलता है और असत्कर्म से दुख मिलता है। मित्राणि, सम्प्रति अग्रेसरामः प्रसंग प्रभागं प्रति। अत्र सुमधुरेण स्वरेण गीता पाठं करोति अस्माकं सहयोगी नरेन्द्र दत्त सीमवालः। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योग्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवाजुवाच अशोच्यानन्वशोचत्वम् प्रज्ञावादाश्च भाषसे गतासु न गतासुश्च नानुशोचन्ति पण्डिताः। न त्वेवाहं जातु नासं न त्वं मे मे जनाधिपाः। न चैव न भविष्यामः सर्वे वयमतः परम्। अयि जागरूकाः श्रोतारः, इह परिवर्तिनि संसारे प्रतिदिनं नूतनानि विविधानि परिवर्तनानि अक्षिरक्षी भवन्ति। तेषां ज्ञानम् अस्मत्कृते नितराम् आवश्यकम्। अतः एतदेव तथ्यं मनसि निधाय प्रस्तूयते साप्ताहिको वैश्विकः वृत्तान्तः साप्ताहिकी वार्ताभागे। अद्य अशेष जगतः साप्ताहिक्यो वार्ताः आदाय उपस्थितो वर्तते अस्मदीयः सहयोगी पुरुषोत्तम शर्मा। उत्तराखण्डस्य चमोली जनपदे हिमस्खलन दुर्घटनायाः अनन्तरं तत्र साहाय्योद्धार कार्यं युद्धस्तरे प्रवर्तते। सैन्यबलं राष्ट्रियापदुद्धारबलंश्च समेत्य संस्थानानि जनानां साहाय्यं विधातुं प्रयतमानाः सन्ति। दीनदयालोपाध्यायस्य पुण्यतिथौ प्रधानमन्त्रिणा नरेन्द्रमोदिना भाजपादलस्य संसत्सदस्याः सम्बोधिताः। अत्रावसरे तेनोक्तं यत् आत्मनिर्भर भारताभियानं श्रमिकाणां निर्धनानां वञ्चितजनानां च भविष्य निर्माणस्य माध्यमं जायते। रक्षामन्त्री राजनाथ सिंहः प्रावोचत् यत् भारतीय सशस्त्रबलैः चीनस्य अनैतिकं कार्याचरणं यथोचितरीत्या समुत्तरितम्। निगदितं च यत् अस्माकं सैनिकाः भारतपक्षतो महत्वपूर्ण स्थानेषु तत्पराः वर्तन्ते। भारते 26 दिनेषु 70 लक्षाधिक जनेभ्यः कोविड सूच्यौषधं प्रदत्तम्। अत्रान्तरे स्वास्थ्य मन्त्रालयेनोक्तं यत् भारते कोविड संक्रमणात् स्वास्थ्यलाभमितिः 97.26% संवृत्ता। भारत इंग्लैंड दलयोः क्रिकेट निकष श्रृंखलायाः द्वितीया क्रिकेट स्पर्धा अद्य प्रारब्धा। श्रृंखलायाः प्रथमा स्पर्धा इंग्लैंड दलेन विजिता।
मान्याः श्रोतारः, अद्य ज्ञान विज्ञानाख्ये प्रभागे अस्माकं सौभाग्येन अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते नाना शास्त्र विशारदाः, संस्कृत संस्कृति सेवा तत्पराः, पद्म विभूषण पद्मश्री ज्ञानपीठ साहित्याकादमी इत्यादिभिः नाना पुरस्कारैः समलंकृताः आचार्याः प्रोफेसर सत्यव्रत शास्त्री महाभागाः। सम्प्रति अस्मदीय सहयोगिना सुनील जोशिना साधितेन संवाद माध्यमेन जानीमः भारतीय ज्ञान विज्ञान प्रवाहं प्रति आचार्य वराणां विचारान्। पद्म विभूषणम् ज्ञानपीठम् चेत्यादिभिः अन्यैश्च विशिष्टौ वैदेशिकालङ्करणैः विभूषितानां प्रथित संस्कृत विदुषां प्रोफेसर सत्यव्रत शास्त्रिणः गेहे प्रवर्तते अद्य अयम् विशिष्टः संवादः श्रोत्रिजन ज्ञान वर्धनाय। आकाशवाणी पक्षतः अहम् भवद्भ्यः संस्कृत साप्ताहिकी इति कार्यक्रमे अस्मिन् स्वागतो वचांसि प्रकटयामि। संस्कृत संस्कृति सेवकाः शास्त्रीवर्याः नमस्काराः। अहमपि अस्मिन् कार्यक्रमे समुपस्थितः इति ममापि महान् आनन्दः। शास्त्रीवर्याः, भवद्भिः अनेकानि वर्षाणि यावत् प्रातिनिध्यम् विहितम् भारतस्य थाईलैंड देशे। भवन्तः थाई भाषायाम् अपि सन्ति पारंगताः। संस्कृतस्य थाई भाषायां यो ध्वन्यात्मक साम्यता प्रभावो भवद्भिः अनुभूतः तत् कृपया अस्माभिः समं विनिमयी कुर्वन्तु इति। तत् बहवः शब्दास्तत्र संस्कृतमूलाः, तैः संस्कृतादेव थाई भाषया ते गृहीताः। नाना वर्षाणि यावत् ते शब्दाः प्रयोगम् अवतीर्णास्तत्र। आश्चर्यमिदं यथा कथं ते सर्वे संस्कृतशब्दाः थाई भाषया आत्मसात् कृताः, थाई भाषानुभूतास्ते जाताः। तत्र कियत् योति कीर्ति यशः, यश तर्हि यः तालवशकार सकाररूपेण उच्चार्यते, यः अन्तिमः सकारः भवति तस्य तत्र तकाररूपेण उच्चारणं भवति, अन्तिमः लकारः भवति तस्य नकाररूपेण उच्चारणं भवति, रकारः अन्तिमः तस्य नकाररूपेण उच्चारणं भवति, राजकुमार इति राजकारस्य छकाररूपेण उच्चारणं राजकुमान् इति। एवं तत्र यथा यथा पदवी उत्कृष्टा भवति तथा तथा भूयानि संस्कृतशब्दप्रयोगः तत्र भवति, यथा जामाता इति शब्दः। तत्र सामान्यजनेषु जामाता इत्युक्ते तत्र भवति लुक्खो इति शब्दः, परन्तु अभिजात्यवर्गे तत्र छामदा इति शब्द एव। छामदा इति जकारस्य चकाररूपेण उच्यते, तकारस्य दकाररूपेण चेत् नयं भेदः। यथा घडा इत्यत्र टकाररूपेण उच्चारणं भवति, तत्र छामदा इति भवति। भार्या भार्या बहुल संस्कृतशब्दप्रयोगः। शास्त्रीवर्याः, दक्षिणेशिया इति आग्नेय दिग्स्थितस्य थाईलैंडस्य वैभवं भवद्भिः स्वकीये काव्ये अपि वर्तते निरूपितम्। तत् काव्यात् पद्यांशान् श्रोतुं व्याकुलीभूतौ अस्मदीय कर्णौ। कृपया स्वकीयेन मुखारविन्देन संश्रावयन्तु कतिपय पद्यांशान् इति। मया स्वकीये काव्ये थाईदेशवदासम् इत्यत्र आग्नेय शब्द इत्येव प्रयुक्तः। तत्र आग्नेयदिङ्मण्डलमौलि अस्तीशियानामनि सुप्रसिद्धे द्वीपे विशालेति विशालकीर्तिः, आग्नेयदिङ्मण्डलमौलिभूतो देशोति रम्यो भुवि थाईलैण्डः, श्यामेति नामाति पुराणमस्य, श्यामेति नामाति पुराणमस्य ख्यातं पुराणादिषु यद्विहाय, थाईति जात्यद्धुषितत्वहेतोर्यं थाईलैण्डम् कथयन्ति लोका। राजा प्रजारञ्जनमादधानः सर्वात्मना बुद्धवच प्रमाणः, अतुल्यतेजः पदवीं दधानः, प्रशास्त्रियं भूमिबलाभिधानः, दस्य देशस्य तस्यास्ति वृषं विशालः, कण्ठे भुवः शुभ्रतरेव माला, ऐश्वर्य सौन्दर्य विलासधानी, बैंकाक नाम्नी खलु राजधानी। शास्त्रीवर्याः, भवद्भिः थाई देशीयां रामकथाम् अवलम्ब्य श्रीरामो कीर्ति महाकाव्यं वर्तते विरचितम्। थाईलैंड देशस्य श्रीरामो कथा प्रदर्शनस्य का विद्यते विशेष पद्धतिः शोभा च। रामायणपात्राणां तत्र विशेषः आकारः, तत्र एवञ्च वर्णोऽपि विशेषः। यथा रामः तत्र हरितवर्णः, लक्ष्मणः सुवर्णवर्णः, हनुमान् श्वेतवर्णः,
एवञ्च सुग्रीवः रक्तवर्णः तर्हि यानि यानि पात्राणि यदि मञ्चे समुपस्थितानि भवन्ति एवञ्च भूपाभिनयोऽपि तत्र भवति तर्हि तत्रापि द्रष्टारः तदभिनयम् तत्र मञ्चनं वा ते अवगच्छन्ति अयं तस्य तस्य पात्रस्य प्रतिनिधित्वं करोति इति ते तत्र एवं तत्परिचयो भवति एवं च प्रस्तुति विषये तत्र केचन प्रस्तोतारः तत्र कोणे तिष्ठन्ति ते रामकथां प्रस्तुवन्ति अन्य अभिनेतारश्च अभिनयं प्रस्तुवन्ति संस्कृतभाषायाः समुन्नतये कीदृशीं योजनां युवजनेभ्यः परिकल्पयितुं कथयिष्यन्ति भवन्तः शास्त्रीवर्याः प्रथमं तावत् सामान्यजनः संस्कृतस्य महत्वं बोध्यः अयं प्रथमः कल्पः अद्यत्वे जनाः संस्कृतं न जानन्ति संस्कृतविषये तेषां ज्ञानमपि नास्ति संस्कृते कियान् ज्ञानराशिरस्ति ते न जानन्ति तर्हि ते सर्वेपि सामान्यजनाः संस्कृतविषयां तु अन्यैव कथा परन्तु सामान्यजनानां कृते संस्कृतस्य महत्वम् अवश्यमेव ज्ञातव्यं बोद्धव्यं च तेन संस्कृतं प्रति तेषाम् उत्साहः जागर्यात् तत्र अस्माकम् अगारे रत्नानि सन्ति महार्हाणि परन्तु तद्विषये न कोऽपि जानाति परन्तु द्वारं यदि उद्घाट्य वयं पश्यामः तर्हि अस्माकं तद्विषये ज्ञानं भविष्यति अस्माकं प्रवृत्तिर्भविष्यति इयम् अस्माकीना भाषा शास्त्रीवर्याः भवन्तः अस्माकं कार्यक्रमस्य नियमिताः श्रोतारः अखिल संस्कृत विश्वस्य च विशेष शोभा भूताः वर्तन्ते मन्ये संवादम् अमुं श्रावं श्रावं श्रोतारः सन्ति कृतकृत्याः विशिष्टाय वार्तालापाय भूयो भूयो धन्यवादाः आकाशवाणी परिवार पक्षतः नमो नमस्ते अहमपि प्रमुदितः यदस्मिन् कार्यक्रमे मम सहभागिता सञ्जाता चलो मिलकर एक शुरुआत करें चलो एक फैसला आज करें मात नहीं तो टोकेंगे करोना को रोकेंगे चलो एक इरादा करते हैं चलो कुछ वादा करते हैं मात नहीं तो टोकेंगे करोना को रोकेंगे प्रथितानां संस्कृत संस्कृति सेवकानां प्रोफेसर सत्यव्रत शास्त्री वर्याणां प्रेरकाणि वचनानि श्रुत्वा वयं नितराम् आप्लाविताः जाताः अयि संस्कृत समाराधकाः आगच्छन्तु संस्कृत दिग्दर्शिनी प्रभागे यत्र विश्वस्मिन्नपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीय सहयोगिनी सुषमा कुमारी मोतीलाल नेहरू महाविद्यालय संस्कृत परिषद एवं संस्कृत भारत्याः संयुक्त तत्वावधाने संस्कृत सम्भाषण शिविरं समायोजितम् शिविरमिदं दिल्ली विश्वविद्यालयस्य संस्कृत विभागाध्यक्षः प्रोफेसर रमेश चन्द्र भारद्वाजः श्रीलाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य उपकुलपतिः प्रोफेसर रमेश कुमार पाण्डेयः च समुद्घाटितम् संस्कृत पत्रकारिता योगायुर्वेद वास्तुशास्त्र प्राच्य विद्यानां संरक्षिका संवर्धिका संस्थायाः दशाब्द पूर्त्योपलक्ष्ये उपराष्ट्रपतिना एम वेंकैया नायडुना लोकसभाध्यक्षेण ओम बिरला महाराष्ट्रस्य राज्यपालेन भगत सिंह कोश्यारिणा संस्कृत पर्यटन मन्त्रिणा प्रह्लाद सिंह पटेलेन च संस्थायाः उल्लेखनीय कार्येषु शुभाशयाः सम्प्रसारिताः उत्तराखण्ड संस्कृत विश्वविद्यालये त्रिदिवसीया पुस्तक प्रदर्शन्याः उद्घाटनं कुलपतिना प्रोफेसर देवी प्रसाद त्रिपाठिना विहितम् अवसरेऽस्मिन् तेन प्रोक्तं यत् एषा प्रदर्शिनी छात्र अध्यापक शोधार्थिनां साहित्य प्रेमिणां च कृते लाभप्रदा वर्तते आईआईटी इति भारतीय प्रौद्योगिकी संस्थानस्य रुड़की परिसरेण संस्कृत भारत्याः तत्वावधाने एकः संस्कृत पाठ्यक्रमः प्रचालितः यः विश्वख्यातिम् अलभत एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति वयं कामयामहे अयि रसिकाः श्रोतारः अद्य मम सहयोगिनी साधना शर्मा प्रस्तौति रुचिकरां ज्ञानप्रदां च बालकथामेकां बाल मनोवल्लरी प्रभागे अद्य अहं भवतां कृते एकां कथां श्रावयामि कथायाः शीर्षकः अस्ति वृत्तः व्याघ्रः एकस्मिन् वने एकः व्याघ्रः वसति स्म सः अत्यन्तः वृत्तः अभवत् अतः सः मृगयां कर्तुं शक्तः न आसीत् सः भोजनाय एकम् उपायम् अचिन्तयत् तत्र
सः व्याघ्रः प्रातः नदी तीरं अतिष्ठत। तस्य पार्श्वे एकं स्वर्णकंकणम् आसीत्। किञ्चित् कालोपरान्तं अतत्र अकस्मात् एकः पथिकः आगच्छत्। पथिकं दृष्ट्वा व्याघ्रः तम् अवदत्, भो पथिक, अत्र आगच्छ, मम हस्तात् एतत् स्वर्णकंकणं भवान् स्वीकरोतु। पथिकः अवदत्, भवान् मां वञ्चयति वा न वा इति अहं कथं जानामि? अहं भवतः कंकणं न स्वीकरोमि इति पथिकः व्याघ्रम् अवदत्। तदा व्याघ्रः अवदत्, अयि भो, भीतिं मा प्राप्नोतु। पूर्वं अहं बहु हिंसकः आसम्, बहून् मृगान् मारितवान्, किन्तु एकस्य साधोः उपदेशात् मम हृदये परिवर्तनं जातम्। इदानीम् अहं मम पापग्रहं प्रायश्चित्तं कर्तुं दानकार्यं करोमि। अपि च अहं वृद्धः अस्मि, मारयितुम् अपि न शक्नोमि। व्याघ्रस्य वचनं स्वीकृत्य पथिकः स्वर्णकंकणं स्वीकर्तुं व्याघ्रस्य समीपम् आगच्छत्। व्याघ्रः तं पथिकं मारयित्वा खादितवान्। अतः उच्यते, दुष्टे कदापि न विश्वसितव्यम्। अहो, रुचिकरा ज्ञानप्रदा च बालकथा। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वेतालः प्रस्तौति राष्ट्रियैक्य द्योतकं संस्कृत हिन्दी कुमाऊनी भाषा संगमम्। प्रथमं वाक्यमस्ति, माघ शुक्ल पंचम्यां वसंत पंचमी परिपाल्यते। पहला वाक्य है, माघ शुक्ल पंचमी के दिन वसंत पंचमी का त्योहार मनाया जाता है। कुमाऊनी में माँ मेहनक शुक्ल पक्ष पंचमी दिन वसंत पंचमी त्योहार बनेंगे जांच। द्वितीयं वाक्यमस्ति, अस्मिन् दिने मातुः सरस्वत्याः पूजार्चनं विधीयते। दूसरा वाक्य है, इस दिन सरस्वती माता की पूजा की जाती है। कुमाऊनी में यह दिन माता सरस्वती पूजा की जैच। तृतीयं वाक्यमस्ति, अस्मिन् दिने जनाः अध्ययन सामग्र्याः पूजनं कुर्वन्ति। तीसरा वाक्य है, इस दिन लोग अध्ययन सामग्री की पूजा करते हैं। कुमाऊनी में यह दिन लोग पढ़ाई समान क्लय पूजा करनी। चतुर्थम वाक्यमस्ति, जनाः परस्परं शिक्षण संबद्धानि उपायनानि अपि यच्छन्ति। चौथा वाक्य है, इस दिन लोग परस्पर पढ़ने लिखने की सामग्री भी देते हैं। कुमाऊनी में यह दिन लोग बाग एक दुहरे के पढ़ाई समान ले दिनी। पंचमं वाक्यमस्ति, विद्यारंभाय अयम दिवसः श्रेष्ठो वर्तते। पांचवा वाक्य है, विद्यारंभ करने के लिए यह दिन श्रेष्ठ है। कुमाऊनी में विद्या लेना लीजी, यह दिन भौल मानी जांच। संस्कृत भाषाया सह कुमाऊनी भाषायाः संयोगोऽयं स्यात् नूनम् आह्लादकरः ज्ञानवर्धकश्च। मित्राणि, इदानीम् आन्वीक्षिकी इत्याख्ये प्रभागे फरवरी मासस्य द्वितीये सप्ताहे घटितानाम् इतिहासगतानाम् कतिपयानाम् घटनानाम् उल्लेखो विधीयते। फरवरी मासस्य दशमे दिनांके आमानितः स्वतंत्रता सेनानिनः राजा बख्तावर सिंहस्य बलिदान दिवसः। फरवरी मासस्य एकादशे दिनांके आसीत् प्रसिद्ध विचारकस्य एकात्म मानव दर्शनस्य प्रणेतुः पण्डित दीनदयालोपाध्यायस्य पुण्यतिथिः। अस्यैव मासस्य त्रयोदशे दिनांके अर्थात् अद्य विद्यते भारत कोकिला इत्युपाधिना विख्यातायाः सरोजिनी नायडू महाभागायाः जन्मदिवसः। अयि प्रियाः श्रोतारः, भवद्भिः सह संवाद प्रवर्तनस्य प्रत्यावर्तन वेला सम्प्रति समापन्नास्ति। कार्यक्रममिमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकीति कार्यक्रम विषये भवन्तः स्वीयोद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल संकेतोऽस्ति संस्कृत साप्ताहिकी sanskrit@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत् तावत् मङ्गलम्।